This is the Dharan Dasad Guru Saina. नन्दिकूजिन भवे वायिनेन नमः त्वमेव वा माता पिता त्वमेव त्वमेव सखा त्वमेव त्वमेव विद्या विद्यात्विणः त्वमेव त्वमेव सर्वं मम देव देव कायेन वाचा चामसेन्द्रेर्वा बुद्ध्यात्मना वा भक्तिप्रभावत् करोमि यद्यत् सकलं पुरस्मै नारायणायति समर्पयामि अच्युतं केशवं रामनारायणं कृष्णरामोदरं वासुदेवं हरिं श्रीधरं माधवं कोपिका नायक रामचंद्र हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे गुरुदेवादत्त अनंता तुलाते ते कसे रे स्तवावे अनंता तुला ते कसे रे नमावे अनंता मुखाचा सदा सस्वरूपम् चिदानन्दकन्दम् जगत्सम्भवस्थान संहारहेतुम् स्व तद्व्यापकं निर्मलं निर्गुणत्वां नमामेश्वरं सद्गुरुं सारिनाथम् भवाम्भोदिमग्ना भावबुद्ध्या सपर्यादि सेवां तृणां कुर्वतां मुक्तिमुक्ति प्रदन्तं नमामीश्वरं सद्गुरुं सायिनाथम् अनेका राममेवाभिरामं सदा षड् जनै संस्तुतं सं न मद्भे जनामोदं भक्तभद्र प्रदन्तं न सद्गुरुं सायिनाथम् अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद् कृपानिधेखिल नृणां सर्वार्थसिद्धिप्रद युष्मत्पादरजप्रभावमतुलं धातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेश पादकमलान् ज्ञान्यक्षरण्यं मम सायिरूपधर रागोत्तमम् भक्तकामविबुद्रुमं माययोपहत चित्तशुद्धये चिन्तयाम्यमर्निशं मुदा शरत् सुधांशु प्रतिमं प्रकाशं कृपात तव सायिनाथ त्वदीयपादाब्जसमाश्रितानां स्वच्छायया तापमपाकरोतु उपासनादैव त सायिनाथ स्तवैर्मयोपासनि तस्त्वम् रमेन्मनोन्मे तव पादयुग्मे भृङ्गो यथाब्जे मकरन्दलुब्धः अनेकजल्मार्जितपापसंशयो भवेद्भवत्पाद सरोज दर्शनात् क्षमस्व सर्वान्द परान्धपुञ्जकान् प्रसीद साये षद्गुरोदयानिधे श्री साईनाथ चरणामृतपोतचित्तास्सत्पादसेवनरतः भक्त्या संसारजन्यदुनितोर्धवनिर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ते स्तोत्रमेतत्पठेद्भक्त्या यो नरस्तन्मना सदा सद्गुरो साईनाथस्य कृपापात्रं भवे रुसो मम प्रियाम्बिका भगिनी बन्धु श्वशुरसा सु गुरु साई मा मरी के रुसो पुसो न सुन बाइ त्या मजन भ्रातृ रे प्रियसगे न ज्ञाते पुसो पुसो सुहृदना सखा स्वजननाप्त बन्धु पुषो परे न गुरुसा वरे केहिसोषो न बला ोरसा पुसो पुसो न च भले बुरे सुजन साधु हीना पुसो वरे न गुरुषायि मजवरी वरे कदे ही रुषो रुषो चतुरतत्ववित् विबुधप्राज्ञाने ऋषो रुसो हि जल पण्डिता हे रुष रुष महिपते यति भज कापसे हे रुषो न जुरुषाई मा कधे ऋषो रुष कवि ऋषे मुनि अनघषे धयोगे रुसो हि गृह देवता निकुल ग्राम देवी रुसो रुसो खलपिशाच हि मलिनडा Gel आशिवभावमा यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमान् सजन्त यत्र पूर्वे साध्या सन्ति देवाः ॐ राजाधिराजाय प्रसय साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः स्वस्ते साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्या धीशात् सार्वभौमः सार्वायुशान्तादा परार्धात् पृथिव्यै समुद्रपर्यन्ताया हे कराळिति तदप्येष भिगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रहे आवीक्षितस्य कामप्रियर् विश्वे देवा सभासदैति इति श्रीनारायण वासुदेवाय सचिदानन्द सद्गुरु महाराज की जय कृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा वापराधं विहितमविहितं वा सर्वमे तत् जय जय करुणाब्धे श्रीप्रभो सायिनाथ श्रीसच्चिदानन्दसद्गुरो सायिनाथ महाराज